शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। अगजानन पद्मार्कं गजाननमहर्निशम् अनेकदन्तं भक्तानाम् एकदन्तमुपास्महे। श्रीमहागणपतये नमः। गुरवे सर्वलोकानां विषजे भवरोगिणां निधये सर्वविद्यानां श्रीदक्षिणामूर्तये नमः। अस्मद्गुरुचरणारविन्दाभ्यां नमः। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं। ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां श्रीहयग्रीवमुपास्महे। श्रीहयग्रीवमूर्तये नमः। सरस्वति नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। श्रीमहासरस्वत्यै नमः। उमाकोमलहस्ताब्ज सम्भावितललाटकम् हिरण्यकुण्डलं वन्दे कुमारं पुष्करस्रजं। வெற்றிவேல் முருகனுக்கு ஹரஹரோஹரா. லோகவீரியம் மகாபூஜ்யம் சர்வரக்ஷாகரம் விபும் பார்வதி ஹிருதயானந்தம் சாஸ்தாரம் பிரணமாம்யகம். சுவாமியே சரணமையப்பா. வாகர்த்தாவிவ சம்பிருக்தௌ வாகர்த்த பிரதிபத்தயே ஜகதः பிதரௌ வந்தே பார்வதி பரமேஸ்வரௌ. ஸ்ரீ பார்வதி பரமேஸ்வராभ्यां நமः। कोमलं पूजयन् वेणुं श्यामलोऽयं कुमारक वेदवेद्यं परब्रह्म तस्मै श्रीगुरवे नमः। अस्मद्गुरुचरणारविन्दाभ्यां नमः। श्रीकृष्ण गोविन्द हरे मुरारे श्रीनाथ नारायण वासुदेव। श्रीकृष्ण गोविन्द हरे मुरारे श्रीनाथ नारायण वासुदेव। श्रीकृष्ण गोविन्द हरे मुरारे श्रीनाथ नारायण इन्द्रस्त्रु वासुदेव। पीताम्बरं करविराजितचक्रशङ्खकौमोदकी सरसिजं करुणासमुद्रं राधासहायम् अतिसुन्दरमन्दहासं वातालयेशम् अनिशं हृदि भावयामि। कृष्णो रक्षतु मां चराचरगुरुः कृष्णं नमस्ये सदा। कृष्णेनैव सुरक्षितोऽहमसकृत् कृष्णाय दत्तं मनः। कृष्णादेव समुद्भवो मम विभो कृष्णस्य दासोऽस्म्यहं। कृष्णे भक्तिरचञ्चलास्तु भगवन् हे कृष्ण तुभ्यं नमः। श्रीगुरुवायूरप्पा शरणं नम्राणां सन्निधत्ते सततमपि पुरस्तैरणभ्यर्थितानपि आर्तान् कामानजस्रं वितरति परमानन्दसान्द्रां गतिं च। इत्थं निःशेषलभ्यो निरवधिकफलः पारिजातो हरे त्वं क्षुद्रं तं शक्रवाटी ध्रुममभिलषति व्यर्थमर्त्यव्रजोऽयम्। श्रीगुरुवायूरप्पा शरणं श्रीभट्टपादम् अनिशं हृदि भावयामि। वंशी विभूषितकरात् नवनीरधाभात् पीताम्बरात् अरुणबिम्बफलाधरोष्टात् पूर्णेन्दुसुन्दरमुखात् अरविन्दनेत्रात् कृष्णात् परं किमपि तत्त्वमहं न जाने। കൈരണ്ടും കൂപ്പി ഞാൻ വീണ്ടും ഇറക്കുന്നു നീരജലോചന നിന്നോടായി. ഏതീനു മഞ്ഞനെ കുമ്പീരേണ്ടാത്തോരു രീതിയിൽ നീ എന്നെ പാലിക്കെന്നായി. കൃഷ്ണ ഹരേ ജയ കൃഷ്ണ ഹരേ ജയ കൃഷ്ണ ഹരേ ജയ കൃഷ്ണ ഹരേ. Good morning, everyone. All right, so we can get started. I think Madhu, you're going first, right? I'll be on mute. हरि ओम्। श्री कृष्णाय परब्रह्मणे नमः। दशकं 11 सनकादि नाम वैकुंठ प्रवेश वर्णनम जय विजय शाप वर्णनम हिरण्यकशिपु हिरण्याक्ष उत्पत्ति वर्णनम। क्रमेण सर्गे परिवर्धमाने कदापि दिव्या सनकादयस्ते
भवद्विलोकाय विकुण्ठलोकं प्रपेदिरे मारुतमन्दिरेश मनोज्ञनैश्रेयसकाननाद्यैः अनेकवापी मणिमन्दिरैश्च अनूपमं तं भवतो निकेतं मुनीश्वराः प्रापुरतीतकक्ष्याः भवद्दिदृक्षून् भवनं विविक्षून् द्वास्थौ जयस्तान् विजयोऽप्यरुन्धाम् तेषां च चित्ते पदमाप्यकोपः तेषां च चित्ते पदमापकोपः सर्वं भवत्प्रेरणयैव भूमन् वैकुण्ठलोकानुचितप्रचेष्टौ कष्टौ युवां दैत्यगतिं भजेतम् इति प्रशप्तौ भवदाश्रयौ तौ हरिस्मृतिर्नोस्त्विति नेमतुस्तान् तदेतदाज्ञाय भवानवाप्तः सहैव लक्ष्म्या बहिरम्बुजाक्ष खगेश्वरां सार्पितचारुबाहुः आनन्दयंस्तानभिराममूर्त्या प्रसाद्य गीर्भिस्तुवतो मुनीन्द्रान् अनन्यनाथावथ पार्षदौ तौ संरम्भयोगेन भवैस्त्रिभिर्माम् उपेतमित्यात्तकृपं न्यगादीः त्वदीयभृत्यावथ काश्यपातौ सुरारिवीरावुदितौ द्वौ सन्ध्यासमुत्पादनकष्टचेष्टौ यमौ च लोकस्य यमाविवान्यौ हिरण्यपूर्वः कशिपुः किलैकः परो हिरण्याक्ष इति प्रतीतः उभौ भवन्नाथमशेषलोकं रुषाण्यरुन्धां निजवासनान्धौ तयोर्हिरण्याक्ष महासुरेन्द्रो रणाय धावन्ननवाप्तवैरी भवत्प्रियां क्ष्मां सलिले निमज्य चचार गर्वाद्विनदन् गदावान् ततो जलेशात् सदृशं भवन्तं निशम्य बभ्राम गवेषयंस्त्वां भक्तैकदृश्यस्य कृपानिधि त्वं निरुन्धिरोगान् मरुदालयेश। श्री कृष्णाय परब्रह्मणे नमः। श्री कृष्णाय परब्रह्मणे नमः। दशकं 12 वराहावतार वर्णन। स्वायम्भुवो मनुरतो जनसर्गशीलो दृष्ट्वा महीमसमये सलिले निमग्नां स्रष्टारमापशरणं भवदङ्घ्रिसेवादुष्टाशयं मुनिजनैः सह सत्यलोके कष्टं प्रजा सृजति मय्यवनिर्निमग्ना स्थानं सरोज भव कल्पय तत्प्रजानाम् इत्येवमेष गतितो मनुना स्वयंभूः अम्बोरुहाक्ष तव पादयुगं व्यचिन्तीत्। हा हा विभो जलमहं न्यबिबं पुरस्तात् अद्याभिमज्जति मही किमिहं करोमि इत्थं त्वदङ्घ्रियुगलं शरणं यदोऽस्य नासात्पुटात् समभव शुशुकोलरूपी अङ्गुष्ठमात्रवपुरुत्पतितः पुरस्तात् भूयोदकुम्भिसदृशत्समजृम्भदास्त्वम् अभ्रेतदाविदमुदीक्ष्य भवन्तमुच्चैः विस्मेरतां विधिरगात् सहसूनुभिः स्वैः गोसावचिन्त्य महिमा किटिरुद्दितो मे नासात्पुटात् किमु भवेत् अजितस्य माया इत्थं विचिन्तयति दातरिशैलमात्रः सत्यो भवन् किल जगर्चितघोरघोरम् तं ते निनादमुपकर्ण्य जनस्तपस्ताः सत्यस्थिताश्च मुनयो नुनुवुर्भवन्तं तत्स्तोत्रहर्षुलमनाः परिणत्य भूयः
तोयाशयं विपुलमूर्तिरवादरस्त्वम् ऊर्ध्वप्रसारि परिधूम्रविधूतरोमा प्रोत्क्षिप्तवालतिरवाङ्गमुखघोरगोणः दूर्णप्रदीर्णजलदः परिपूर्णदक्ष्णा स्तोत्रोन्मुनीन् शिशिरयन्नवतेरितत्वम् अन्तर्जलं ददनु सङ्कुलनक्रचक्रं भ्राम्यत्तिमिङ्गिलकुलं कलुषोर्मिमालम् आविश्य भीषणरवेण रसातलस्तान् आगम्पयन् वसुमतीम् अगवेशयस्त्वम् दृष्ट्वा ददैत्यहतकेन रसातलान्ते संवेशितां झटिति कूटकिटिर्विभो त्वम् आपातुकान् अविगणय्य सुरारिकेटान् दंष्ट्राङ्गुरेण वसुधाम् अदधात् सलीलम् अभ्युत्तरन्नतधरां दशनाग्रलग्नमुस्ताङ्गुराङ्गित इवादिक भीवरात्मा अभ्युत्तरन्नतधरां दशनाग्रलग्नमुस्ताङ्गुराङ्गित इवादिकभीवरात्मा उद्धूतघोरसलिलाज्जलतेरुदञ्जन् क्रीडावराहवपुरीश्वर पाहि रोगात्। श्रीकृष्णाय परब्रह्मणे नमः। श्रीकृष्णाय परब्रह्मणे नमः। दशकं 13 हिरण्याक्षवधवर्णनम्। हिरण्याक्षं तावद्वरद भवदन्वेषणपरं चरन्तं सांवर्ते पयसि निजजङ्घापरिमिते भवद्भक्तो गत्वा कपटपटुधीर्नारदमुनिः शनैरुचे नन्दन्दनुजमपि निन्दंस्तव बलम् समायावि विष्णुर्हरति भवदीयां वसुमतीं प्रभो कष्टं कष्टं किमिदमिति तेनाभिगदितः नदन् क्वासौ क्वासाविति समुनिना दर्शितपतो भवन्तं सम्प्रापद धरणिधरमुद्यन्तमुदकात् अहो आरण्योऽयं मृग इति हसन्तं बहुतरैः दुरुक्तैर्विद्यन्तं तिदिसुतमवज्ञाय भगवन् महीं दृष्ट्वा दंष्ट्रा शिरसि चकितां स्वेन महसा पयोधावादाय प्रसवमुदं युक्त्वा मृदविदौ गदापाणौ दैत्ये त्वमपि हि गृहीतोन्नतगदो नियुद्धेन क्रीडन् घटघटरवोद्गुष्टवियता रणालोकौत्सुक्यान्मिलति सुरसङ्गे द्रुतममुं निरुन्ध्याः सन्ध्यातः प्रथममिति दात्रा जगदिशे गदोन्मर्दे तस्मिन् तव खलु गदायां दितिभुवो गदाघाताद् भूमौ झटिति पतितायामहह भोः मृदुस्मेरास्यस्त्वं धनुजकुलनिर्मूलनचणं महाचक्रं स्मृत्वा करभुवि दधानोरुरुचिषे ततः शूलं कालप्रतिमऋषि दैत्ये विसृजति त्वयि चिन्तत्येन करकलितचक्रप्रहरणात् समारुष्टो मुष्ट्यां सकलुवितुदंस्त्वां समतनोत् गलन्माये मायाः त्वयि किल जगन्मोहनकरीः भवच्चक्रज्योतिष्कनलवनिपातेन विदुते ततो मायाचक्रे विततगणरोषान्दमनसम् गरिष्ठाभिर्मुष्टिप्रहृतिभिः अभिनन्दम् असुरं कराग्रेण स्वेन श्रवणपदमूले निरवधिः महाकाय सोऽयं तव करसरोजप्रमथितो गलद्रक्तो वक्त्राद् अपतदृशिभिः श्लाघितहतिः तदा त्वामुद्धाम प्रमदपरविद्योतिहृदया मुनीन्द्रा सान्द्राभिः स्तुतिभिरनुवन्नध्वरतनुम्
त्वचिच्छन्दो रोमस्वपि कुशगणश्चक्षुषि घृतम् चतुर्होतारोऽङ्घ्रौ सृगपि वदने चोदरयिडा ग्रहा जिह्वायां ते परपुरुषकर्णे च चमसाः विभो सोमो वीर्यं वरदगलदेशेऽप्युपसदः मुनीन्द्रैरित्यादिस्तवनमुकरैर्मोदितमनाः महीयस्या मूर्त्या विमलतरकीर्त्या च विलसन् स्वधिष्ण्यं सम्प्राप्तः सुकरसविहारी मधुरिपो निरुन्द्यारोगं मे सकलमपि वातालयपते। श्रीकृष्णाय परब्रह्मणे नमः। ओम श्रीकृष्णाय परब्रह्मणे नमः। दशकं 14 कपिलोपाख्यानम्। समनुस्मृततावकाङ्घ्रियुग्मः समनुः पङ्कजसम्भवाङ्गजन्मा निजमन्तरमन्तराय हीनं चरितं ते कथयन् सुखं निनाय समये खलु तत्र कर्दमाख्यो गृहिणच्छाय भवस्तदीयवाच धृतसर्गरसो निसर्दरं यं भगवं स्वां मयुतं समाशिषेवे गरुडोपरि कालमेघकम्रं विलसत्केलिसरोजपाणिपद्मं हसितोल्लसिताननं विभो त्वं वपुराविष्कुरुषे स्म कर्दमाय स्तुवते पुलकावृताय तस्मै मनुपुत्रीं दयितां न वापि पुत्रीः कपिलं च सुतं स्वमेव पश्चात् स्वगतिं चाप्यनुगृह्य निर्गतो भूः समनुष्यतरूपया महिष्या गुणवत्या सुतया च देवहूत्या भवदीरितनारदोपदिष्टः समगात् कर्दममागति प्रतीक्षम् मनुनो प्रहृतां च देवहूतिं तरुणीरत्नमवाप्य कर्दमोऽसौ भवदच्छन निर्वृतोऽपि तस्यां दृढशुश्रूषणया दधौ प्रसादम् स पुनस्त्वदुपासनप्रभावात् दयिता कामकृते कृते विमाने वनिता कुलसङ्कुलो नवात्मा व्यहरद्देवपथेषु देवहूत्या शतवर्षमधव्यतीत्य सोऽयं नवकन्या समवाप्य धन्यरूपाः वनयान समुद्यतोऽपि कान्ता हृतकृत्वज्जननोत्सुकोऽन्यवात्सीत् निजभर्तृगिरा भगवन्निषेवा निरताय मथ देवहूत्या कपिलस्त्वमजायधा जनानां प्रथयिष्यन् परमात्मतत्त्वविद्याम् वनमेयुषि कद्दमे प्रसन्ने मत सर्वस्वमुपादिशन् जनन्यै कपिलात्मकवायुमन्दिरेश त्वरितं त्वं परिपाहि मां गदौघात्। श्रीकृष्णाय परब्रह्मणे नमः। श्रीकृष्णाय परब्रह्मणे नमः। दशकं 15 कपिलोपदेशम्। मदिरिह गुणसक्ता बन्धकृत्वेष्वसक्ता तु अमृतकृतु परुन्धे भक्तियोगस्तु सक्तिं महदनुगमलभ्या भक्तिरेवात्र साध्या कपिलतनुरिति त्वं देवहूत्यै निकादीः प्रकृतिमहदहङ्काराश्च मात्राश्च भूतानि अभिहृतभिदशाक्षी पुरुषः पञ्चविंशः इति विदितविभागो मुच्यते सौ प्रकृत्या कपिलतनुरिति त्वं देवहूत्यै निकादीः प्रकृतिगतगुणौखैः नाज्यते पुरुषोऽयं यदि तु सजति तस्यां
तद्गुणास्तं भजेरन् मदनुभजन तत्त्वालोचनैः साप्यपेयात् कपिलतनुरिति त्वं देवहूत्यै न गादीः विमलमतिरुपात्तैः आसनाद्यैर्मदङ्गं गरुडसमधिरूढं दिव्यभूषायुताङ्गम् रुचितुलिततमालं शीलयेतानुवेलं कपिलतनुरिति त्वं देवहूत्यै न गादीः मम गुणगणलीला कर्णनैः कीर्तनाद्यैः मयि सुरसरिदोखप्रख्यचित्तानुवृत्तिः भवति परमभक्तिः साहि मृत्योर्विजेत्री कपिलतनुरिति त्वं देवहूत्यै न गादीः अहह बहुलहिंसा सञ्चिदार्थैः कुटुम्बं प्रतिदिनमनुपुष्णन् स्त्रीजिदो बाललाळी विशदिः गृहसक्तो यादनां मय्यभक्तः कपिलतनुरिति त्वं देवहूत्यै न गादीः युवति जठरखिन्नो जातबोधोऽभ्यकाण्डे प्रसवगलितबोधः पीडयो लङ्घ्य बाल्यं पुनरभिबद मुह्यत्येव तारुण्यकाले कपिलतनुरिति त्वं देवहूत्यै न गादीः पितृसुरगणयाजी धार्मिको यो गृहस्थः स च निपतति काले दक्षिणाद्धोपगामी मयि निहितमकामं कर्मतूदक्पदार्थं कपिलतनुरिति त्वं देवहूत्यै न गादीः इति सुविदितवेद्यां देवहे देवहूतिं कृतनुदिमनुगृह्य त्वं गदो योगिसङ्घैः विमलमतिरथासौ भक्तियोगेन मुक्ता त्वमपि जनहितार्थं वर्तसे प्रागुदीच्यां परम किमु बहुक्त्या त्वत्पदाम्भोजभक्तिं सकलभयविनेत्रीं सर्वकामोपनेत्रीं वदसि खलु दृढं त्वं तद्विधूयामयान्मे गुरुपवनपुरेश त्वय्युपाधत्स्वभक्तिं श्रीकृष्णाय परब्रह्मणे नमः। दशकं 16 नरनारायणावतारवर्णनं दक्षयागवर्णनं च दक्षो विरिञ्च तनयो नथ मनोस्तनूजां लब्ध्वा प्रसूतिमिह षोडश चापकन्याः धर्मे त्रयोदश ददौ पितृषु स्वधांश्च स्वाहां हविर्भुजि सतीं गिरिशे त्वदंशे मूर्तिर्हि धर्मगृहिणी सुषुवे भवन्तं नारायणं नरसखं महितानुभावं यज्जन्मनि प्रमुदिताः कृतदूर्यघोषाः पुष्पोत्करान् प्रववृषुर्नुनुवुः सुरौघाः दैत्यं सहस्रकवचं कवचैः परीतं साहस्रवत्सर तपःसमराभिलव्यैः पर्यायनिर्मिततपःसमरौ भवन्तौ शिष्टैककङ्कटममुं न्यहतां सलीलम् अन्वाचरन्नुपदिशन्नपि मोक्षधर्मं त्वं भ्रातृमान् पदरिकाश्रममध्यवात्सीः शक्रोथ तेषमतपोबलनिस्सहात्मा दिव्याङ्गना परिवृतं प्रजिगायमारं कामो वसन्तमलयानिलबन्धुशाली कान्ताकटाक्षविशिखैर्विकसद्विलासैः विध्यन्मुहुर्मुहुरकम्बमुदीक्ष्य च त्वां भीरुस्त्वयाथ जगते मृदुहासभाजा भीत्यालमङ्गजवसन्तसुराङ्गनावो मन्मानसं द्विहजुहुत्वमिति ब्रुवाणः त्वं विस्मयेन परितस्तुवतामतैषां प्रादर्शयस्वपरिचारककातराक्षीः सम्मोहनाय मिलिता मदनादयस्ते त्वद्दासिका परिमलैः किल मोहमापुः
दत्तां त्वया च जगृहुस्त्रपयैव सर्वस्वर्वासि गर्वशमनीं पुनरुर्वशीं तां दृष्ट्वोर्वशीं तव कथां च निशंसचक्रः पर्याकुलो जनिभवन्महिमावमर्शात् एवं प्रशान्तरमणीयतरावतारात् त्वद्दोतिको वरद कृष्णतनुस्त्वमेव दक्षस्तु धातुरतिलालनया रजान्धो नाद्यादृतस्त्वयि च कष्टमशान्तिरासीत् येन व्यरुन्धस भवत्तनुमेव शर्वं यज्ञे च वैरपिशुने स्वसुतां व्यमानीत् क्रुद्धेशमर्दितमखः स तु कृत्तशीर्षो देवप्रसादितहरादतलब्धजीवः त्वत्पूरितकृतुवरः पुनरापशान्तिं सत्वं प्रशान्तिकर पाहि मरुत्पुरेश। श्रीकृष्णाय परब्रह्मणे नमः। श्रीकृष्णाय परब्रह्मणे नमः। दशकं 17 ध्रुवचरितवर्णनम्। उत्तानपादनृपतेर्मनुनन्दनस्य जाया बभूव सुरुचिर्नितरामभीष्टा अन्यासु नीतिरिति भर्तुनादृतासां त्वामेव नित्यमगितिः शरणं गताभूत् अंके पितुः सुरुचिपुत्रकमुत्तमं तं दृष्ट्वा ध्रुवः किल सुनीतिसुतोऽधिरोक्ष्यन् आचिक्षिपे किल शिशुसुतरां सरूच्या दुस्सन्त्यजा खलु भवद्विमुखैरसूया त्वन्मोहिते पितरि पश्यति दारवश्ये दूरं दुरुक्तिनिहतः सगतो निजाम्बां सापि स्वकर्मगतिसन्तरणाय पुंसां त्वत्पादमेव शरणं शिशवे शशंस आकर्ण्यसोऽपि भवदर्चननिश्चितात्मा मानी निरेत्य नगरात् किल पञ्चवर्षः सन्दृष्टनारदनिवेदितमन्त्रमार्गः त्वामारराध तपसा मधुकाननान्ते ताते विषण्ण हृदये नगरीं गतेन श्रीनारदेन परिसान्त्वितचित्तवृत्तौ बालस्त्वदर्पितमनः क्रमवर्धितेन निन्ये कठोरतपसा किल पञ्चमासान् तावत्तपोबलनिरुच्छ्वसिते दिगन्ते देवार्तितस्त्वमुदीयत् करुणार्द्रचाचेताः त्वद्रूपचिद्रसनिलीनमतेः पुरस्तात् आविर्बभूवित विभो गरुडाधिरूढः त्वद्दर्शनप्रमदभारतरङ्गितं तं दृग्भ्यां निमग्नमिव रूपरसायने ते तुष्टूषमाणमवगम्य कपोलदेशे संस्पृष्टवानसि दरेण तथाधरेण तावद्विबोध विमलं प्रणुवन्तमेनम् आभाषथास्त्वमवगम्य तदीयभावम् राज्यं चिरं समनुभूय भजस्व भूयः सर्वोत्तरं ध्रुवपदं विनिवृत्तिहीनम् इत्यूचिषित्त्वयि गते नृपनन्दनोऽसौ आनन्दिता किल जनो नगरीमुपेतः रेमे चिरं भवदनुग्रहपूर्णकामः ताते गते च वनमादृतराज्यभारः यक्षेण देव निहते पुनरुत्तमेऽस्मिन् यक्षैः स युद्धनिरतो विरतो मनुक्त्या शान्त्या प्रसन्न हृदया धनदादुपेतात् त्वद्भक्तिमेव सुदृढामनुव्रोन्महात्मा अन्ते
पुरुषनीतमिविमानयातो मात्रा समं ध्रुवपदे मुदितो यत्मास्ते एवं स्वभृत्य जनपालनलोलधीस्त्वं वातालयाधिपनिरुन्धि ममामयौघान्। श्रीकृष्णाय परब्रह्मणे नमः। श्रीकृष्णाय परब्रह्मणे नमः। दशकं 18 ऋतुचक्रवर्तिचरितम्। जातस्य ध्रुवकुल एव तुङ्गकीर्तेः अङ्गस्य व्यजनिसुदस्सल्पेन नाम यद्धोष व्यदितमदिस राज्यवर्यः त्वत्पादे निहितमनावनं गदोऽभूत् पावोभिक्षिदितलपालनाय वेनः पौराद्यैरुपनिहितः कठोरवीर्यः सर्वेभ्यो निजबलमेव सम्प्रशंसन् भूचक्रे तव यजनान्ययं न्यरौत्सीद् सम्प्राप्ते हितकथनाय तापसौखे मत्तोऽन्यो भुवनपतिर्न कश्चनेति त्वन्निन्दा वचनपरो मुनीश्वरैस्तैः शापाग्नौ शलभदशामनायिवेनः तन्नाशात् खलजनभिरुकैर्मुनीन्द्रैः तन्मात्रा चिरपरिरक्षिते तदङ्गे त्यक्ताखे परिमथितादोरुदण्डाद् दोर्दण्डे परिमथिते त्वमाविरासीः विख्यातः पृथुरिति तापसोपदिष्टैः सूदाद्यैः परिणुदभ्वा विभूरिवीर्यः वेनार्त्या कबलितसम्पदं धरित्रीम् आक्रान्तां निजधनुषा समामकार्षीः भूयस्तां निजकुलमुख्यवत्सयुक्तैः देवाद्यैः समुचितचारुभाजनेषु अन्नादीनभिलषितानि यानि तानि स्वच्छन्दं सुरभितनो मधुदुहस्त्वम् आत्मानं यजति मखैस्त्वयि त्रिधामन् आरब्धे शततमवाजिमेधयागे स्पर्धालुशतमग एत्यनीचवेषो हृत्वाश्वं तव तनयात् पराजितोऽभूत् देवेन्द्रं मुहुर्दिवाजिनं हरन्दं वह्नौ तं मुनिवरमण्डले जुहूषौ रुन्धाने कमलभवे क्रतोः समाप्तौ साक्षात् त्वं मधुरिपुमैक्षथा स्वयं स्वं तद्दत्तं वरमुपलभ्य भक्तिमेकां गङ्गां देविहितपदः कदाभिदेव सत्रस्तं मुनिनिवहं हितानि शंसन् ऐक्षिष्टा सनकमुखान् मुनिपुरस्तात् विज्ञानं सनकमुखोदितं दधानः स्वात्मानं स्वयमगमोपनान्दसेवी तत्तादृक्पृथुवपुरीश सत्वरं मे रोगौखं प्रशमय वादगेहवासिन्। श्रीकृष्णाय परब्रह्मणे नमः। I can Anyone? try 19. Yeah, who was that? Lalita? Yeah. Okay, great. Yeah. प्राचेतसकथानुवर्णनम् पृथोस्तु नप्ता पृथुधर्मकर्मटः प्राचीनबर्हिर्युवतौ शतधृतौ प्रचेतसो नाम सुचेतसुतान् अजीननत्वत्करुणाङ्कुरानिव पितृसृषा निरतस्य शासनात् भवत्तपस्याभिरता दशाभिते पयोनिधिं पश्चिमतेत्यतत्तते सरोवरं ददृशुल्मनोहरं तदा भवत्तीर्थमिदं समागतो भवो भवत्से वकदर्शनादृतः प्रकाशमासाद्य पुरः प्रचेतसाम् उपादिशद्भक्ततमस्तवस्तवम् स्वतं जपन्तस्तममी जलान्तरे भवन्तमासे विशतायुतं समाः भवत्सुखास्वादर सादमीष्वियान् बभूव कालो ध्रुववन्न शीघ्रता तपोभिरेषा मतिमात्रवर्धिभिः
स यज्ञहिंसा निरतोऽपि पावितः पितापि तेषां गृहयातनारदः प्रदर्शितात्मा भवतात्मयतां ययौ कृपापलेनैव पुरः प्रचेतसां प्रकाशमागाः पदकेन्द्रवाहनः विराजिचक्रादिवरायुधां शुभिः भुजाभिरष्टाभिरुदञ्चितद्युतिः प्रचेतसां तावदयाचतामपि त्वमेव कारुण्यभरात्वरानधाः भवत्विचिन्तापि शिवाय देहिनां भवत्वसौ रुद्रनुतिश्च कामदा अवाप्य कान्तां तनयां महीरुहां तया रमध्वं दशलक्षवत्सरीं सुतोऽस्तु दक्षो ननु दक्षनाश्च मां प्रयास्यदेदिन्य गतो मुदैवतान् ततश्च ते भूतलरोधिनस्तरून् कृधा दहन्तो द्रुहिणेन वारिताः द्रुमैश्च दत्तां तनयामवाप्यतां त्वदुक्तकालं सुखिनोभिरेमिरे अवाप्य दक्षं च सुतं कृधात्वराः प्रचेतसो नारदलब्धया धिया अवापुरानन्दपदं तथाविदः त्वमीश वातालयनाथ पाहि मां श्रीकृष्णाय परब्रह्मणे नमः। श्रीकृष्णाय परब्रह्मणे नमः। दशकं 20 ऋषभयोगीश्वरचरितम्। प्रियव्रतस्य प्रियपुत्रभूताद् आग्निध्रराजादुदितो हि नाभिः त्वां दृष्टवानिष्टदमिष्टिमध्ये तवैव तुष्ट्यै कृतयज्ञकर्म अभिष्टुतस्तस्त्रमुनीश्वरैस्त्वं राज्ञः स्वतुल्यं सुतमर्थ्यमानः स्वयं जनिष्येऽहमिति ब्रुवाणः तिरोदधा बर्हिषि विश्वमूर्ते नाभिप्रियायामथ मेरुदेव्यां त्वमंशतो भूः वृषभाभिधानः अलोकसामान्यगुणप्रभावप्रभाविताशेषजनप्रमोदः त्वयि त्रिलोकी भृतिराज्यभारं निधाय नाभिः सह मेरुदेव्या तपोवनं प्राप्य भवन्निषेवी गतः किलानन्दपदं पदन्ते इन्द्रस्त्वदुत्कर्षकृतादमर्षात् ववर्षनास्मिन्न जना भवर्षे यदा तदा त्वं निजयोगशक्त्या स्ववर्षमेनद्व्यदधासुषं जितेन्द्रदत्तां कमनीं जयन्तीम् अथोद्वहन्नात्मरताशयोऽपि अजीजनत्तत्र शतं तनूजान् येषां क्षितीशो भरतोऽग्रजन्मा नवा भवन् योगिवरा नवान्ये त्वपालयन् भारतवर्षखण्डान् सैकात्वशीतिस्तव शेषपुत्राः तपोबलात् भूसुरभूयमीयुः उक्त्वा सुतेभ्योऽथ मुनीन्द्रमध्ये विरक्तिभक्त्यन्वितमुक्तिमार्गं स्वयं गतः पारमहंस्य वृत्तिम् अधा जडोन्मत्तपिशाचचर्याम् परात्मभूतोऽपि परोपदेशं कुर्वन् भवान् सर्वनिरस्यमानः विकारहीनो विचचारकृत्स्नां महीमहीनात्मरसाभिलीनः शयुव्रतं गोमृककाकचर्यां चिरञ्चरन्नाप्यपरं स्वरूपं दवाहृताङ्गः कुटकाचले त्वं तापान् ममापाकुरुवातनाथ इति श्रीकृष्णाय परब्रह्मणे नमः। श्रीकृष्णाय परब्रह्मणे नमः। दशकं 21 जम्बूद्विपादिषु भगवद् उपासना प्रकारवर्णनम्। मध्योद्भवे भुव इलावृतनाम्नि वर्षे गौरी प्रधान वनिता जनमात्रभाजी
सर्वेण मन्त्रनुतिभिः समुपास्यमानं शङ्कर्षणात्मकमधीश्वर संश्रये त्वां भद्राश्वनामक इलावृतपूर्ववर्षे भद्रश्रवोभिऋषिभिः परिणूयमानं कल्पान्तगूधनिगमोद्धरणप्रवीणं ध्यायामि देवहयशीर्षतनुं भवन्तं ध्यायामि दक्षिणगते हरिवर्षवर्षे प्रह्लादमुख्यपुरुषैः परिसेव्यमानम् उत्तुङ्गशान्तधवलाकृतिम् एकशुद्ध ज्ञानप्रदं नरहरिं भगवन् भवन्तं वर्षे प्रतीचि ललितात्मनि केतुमाले लीलाविशेषललितस्मितशोभनाङ्गं लक्ष्म्या प्रजापतिसुतैष निषेव्यमानं तस्या प्रियाय धृतकामतनुं भजे भवन्तं रम्ये युदीचि खलु रम्यकमनाम्नि वर्षे तद्वर्षनारमनुवर्य सपर्यमानं भक्तैकवत्सलममत्सह भान्तं मत्स्याकृतिं भुवननाथ भजे भवन्तं वर्षं हिरण्मय समावय मौत्तुराहम् आसीनमद्दिधृतिकर्मतकामताङ्गं संसेवते पितृगण प्रवरोर्यमायं तं त्वां भजामि भगवन् परिचिन्मयात्मन् किञ्चोत्तरेषु कुरुष प्रियया धरण्या संसेवितो महितमन्त्रनुतिप्रभेदैः दंशाग्रगृष्टगणपृष्ठगरिष्ठवर्ष्मा त्वं पाहि विघ्ननुत यज्ञवराहमूर्ते यां यां दिशं भजति किं पुरुषाख्यवर्षे संसेवितो हनुमता धृतभक्तिभाजा सीताभिराम परमाद्भुतरूपशाली रामात्मकः परिलसन् परिपाहि विष्णो श्रीनारदेन सह भारतखण्डमुख्यैः त्वं स्वङ्ख्ययोगनुतिभिः समुपास्यमानः आकल्पकालमिह साधुजनाभिरक्षी नारायणो नरसकः परिपाहि भूमन् प्लाक्षेर्करूपमयि साल्मलैन्दुरूपं द्वीपे भजन्ति कुशनामणिवह्निरूपं क्रौञ्चेम्बुरूपमथ वायुमयं च शाखे त्वां ब्रह्मरूपमयि पुष्करणाम्नि लोका सर्वैर्ध्रुवादिभिरुदुप्रकरैर्ग्रहैश्च पुच्छादिकेष्व वयवेष्वभिकल्प्यमानैः त्वं सिं सुमार वपुषा महतामुपास्य सन्ध्याशु रुन्दिनरकं मम सिन्धुसायीन् पाटालमूलभुवि शेषतनुं भवन्तं लोलैककुण्डलविराजिसहस्रशीर्षं नीलाम्बरं धृतहलं भुजगाङ्गनैर्गणाभिर्जुष्टं भजे हरगणान् गुरुगेहनाथा। श्रीकृष्णाय परब्रह्मणे नमः। दशकं 22 अजामिळमोक्षम्। अजामिळो नाम महीसुरः पुरा चरन् विभो धर्मपथान् गृहाश्रमे गुरोर्गिरा काननमेत्य दृष्टवान् सुधृष्टशीलां कुलटां मदाकुलां स्वतः प्रशान्तोऽपि तदा हृताशयः स्वधर्ममुसृज्य तया समारमन् अधर्मकारी दशया भवन् पुनः दधौ भवन्नामयुते सुते रतिम् समृत्युकाले यमराजकिङ्करान् भयङ्करां स्त्रीन् अभिलक्षयन् भियाम् पुरामनात्वत् स्मृतिवासनाबलात् जुहावनारायणनामकं सुतम् दुराशयस्यापि तदा त्वनिर्गता त्वदीयनामाक्षरमात्र वैभवात्
पुरोभिपेतुर्भवदीयपार्षदाः चतुर्भुजाः पीतपटा मनोरमाः अमुञ्च सम्पाश्य विकर्षतो भटान् विमुञ्चते त्यारुरुधुर्बलादमि निवारितास्ते च भवज्जनैस्तदा तदीयपापं निखिलं न्यवेदयन् भवन्तु पापानि कथं तु निष्कृते कृते विभो दण्डनमस्ति पण्डिताः न निष्कृतिः किं विदिता भवादृशाम् इति प्रभो त्वत्पुरुषा बभाषिरे श्रुतिस्मृतिभ्यां विहितात् व्रतादयः पुनन्ति पापं न लुनन्ति वासनाम् अनन्तसेवा तु निकृन्तति द्वयीम् इति प्रभो त्वत्पुरुषा बभाषिरे अनेन भोजन्म सहस्रकोटिभिः कृतेषु पापेष्वपि निष्कृतिः कृता यदग्रहीन्नाम भयाकुलो हरेः इति प्रभो त्वत्पुरुषा बभाषिरे नृणाम बुद्ध्यापि मुकुन्दकीर्तनं दहत्यघौघान् महिमास्य तादृशः यथाग्निरेधांसि यथौषधं गदान् इति प्रभो त्वत्पुरुषा बभाषिरे इति रीतैर्याम्य भटैरपाश्रुते भवद्भटानां च गणे तिरोहिते भवस्मृतिं कञ्चन कालमाचरन् भवत्पदं प्रापि भवद्भटैरसौ स्वकिङ्करावेदन शङ्कितो यमहां त्वदङ्घ्रिभक्तेषु न गम्यतामिति स्वकीयभृत्यान् अशिशिक्ष उच्चकैः सदेव वातालयनाथ पाहि माम् ॐ श्री परब्रह्मणे नमः दशकं 23 दक्षचरितं चित्रकेतु उपाख्यानं च प्राचेतसस्तु भगवन्नपरो हि दक्षः त्वत्सेवनं व्यदित सर्गविवृत्तिकामः आविर्बभूवित तदा लसदष्टबाहु तस्मै वरं तदीदतां च वधूम् असिक्नीम् तस्यात्मजास्त्वयिदमीश पुनः सहस्रं श्रीनारदस्य वचसा तव मार्गमापुः नैकत्र वासं ऋषये स मुमोच शापं भक्तो तमस्तु त्वृषिरनुग्रहमेव मेने षष्ट्या ततो हि हृद्रुभिः सृज कुलौकान् दौहित्रसूनुरतदस्य स विश्वरूपः त्वत्सोस्त्रवर्मिदम् अजाभयदिन्द्रमाजौ देव त्वदीय महिमा खलु सर्वजैत्रः प्राक्सूरसेनन विषये किल चित्रकेतुः पुत्राग्रही निरुपतिरङ्ग्रसप्रभावात् सप्त्वैकपुत्रमद तत्र हदे सभद्रिसङ्गै अमुह्य यत् अवशस्तव माययासौ तं नारदस्तु सममङ्गिरसा दयालुः सम्प्राप्य तावत् उपदर्श्य सुदस्य जीवं कस्यास्मि पुत्र इति तस्य गिरा विमोहं त्यक्त्वं त्वदर्चन विधौ निरुपतिं नियुङ्गत स्तोत्रं च मन्त्रमपि नारदत्तोदलप्त्वा दोषाय शेषवपुषो ननु ते तपस्यन् विद्याधराधिपदिदां सहि सप्तरात्रे लप्त्वाप्यकुण्ठमधिरन्वभजत् भवन्तं तस्मै मृणालधवलेन सहस्रशीर्ष्णा रूपेण पत्तनुदि सिद्धकनावृतेन प्रादुर्भवन्नजिरतो नुदि प्रसन्नो तत्त्वात्मतत्त्वम् अनुगृह्य तिरोद दात
त्वद्भक्तमौलिरथसोऽभिजलक्षलक्षं वर्षाणि हर्षूलमनभुवनेषु कामं सङ्गाभयन् गुणगणं तव सुन्दरीभिः सङ्गादिरे करहिते ललितं चचार अत्यन्तसङ्गविलाय पवत्प्रणुन्नो नूनं च रूप्य किरिमाप्य महत्समाजे निसङ्गमङ्गकृतवल्लभम् अङ्गजारिं तं सङ्गरं परिहसन्त उमयाभिषेपे निःसम्भ्रमस्त्वयम् अयाचितशापमोक्षो वृत्रासुरत्वम् उपगम्य सुरेन्द्रयोधि भक्त्यात्म तत्त्वकथनैस्समर विचित्रं चत्रोरभिब्रह्ममपास्य कथपदं ते त्वत्सेवनेन दिदिरिन्दरवदोत्यताभि तान् प्रत्युतेन्द्र सुहृतो मरुतोऽपि लेपे तुष्टाशयेऽपि शुभदैव भवन्निषेवा तत्तादृशस्त्वमव मां भवनालयेश। ओम कृष्णाय परब्रह्मणे नमः। परब्रह्मणे नमः। दशकं 24 प्रहलाद चरित वर्णनम। हिरण्याक्षे पोट्रि प्रवर वपुषा देव भवता हते शोक क्रोध क्लपित दृष्टय सहजः हिरण्या प्रारंभः कसिपु रामरार तिषदासि प्रतिज्ञे मत्ने तव किल वधार्थं मधुरिपो विद्याधारं घोरं च खलु तपसित्व न चित्रः पुरः स क्षात्कृवान् सुवर्णर रामेर्गद्य मां वरं लब्ध्वा दृप्तो जगदिह भवन्या खमितं सुदननिर्ध्यातः त्वमग्न्यं निहतं त वं भूयशः तत्तव पदमव्याप्तस्य कृपो रभिर्दृष्टेर्नष्ट्रततिथः हृदये सूक्ष्मवपुषः नदन्नाच्छे तत्र किल पौतवने च मुग्यान् विहायातं मत्वा च खलु जितकसि निवरते तत्यासे प्रहल्लाद समजनिसुतो गर्भवस्तुः मुनेर्विनपनीताथि गतभवात् कितमहिमा सवाई जत्यै दैत्व असुरापि समत्ये त्वा विरतिं गतस्त्वां वक्षं कनवरद परमोदहररनथं सुरनयं हस्यं तव चरणनाद्यं निजसुते सधृत्वा दुष्टमा गुरु विरराक्षक चरिमर्मुम् गुरुभ्योक्तं च विदमितदं भद्रयधारधमि त्वपक्रान् सर्वं ततव करणाभक्तत्वव्रते अदिष्टेषु श्रेष्ठं किमित परिपिस्त तनये भवभक्तिं व्रयाय मभिवहति प्रख्यकुरदृत्तिः गुरुभ्यो रोदिस्तव सहजमात्रेस्त अभिवन् वधोपयानस्मिन् वयतु न भवत्पादसरणे
तासुकुलार्विदः सुबहुमहितो दिग्जनै महा सर्पैर्दष्टपि ज्ञान पियान सनघर हरविदुत्तः गिरि sorry गिरि Mangal, Shubha, like, looks like you have bad cold. Okay, yeah. yeah, I have a flu. I'm trying my best to at least finish this. Yeah. Sorry about that. Gridyatvavishtabhayah paramatmana viboho त्वयि न सतमतवत् किमपि न निबध्मतः तताह सङ्कविष्टास पुनरदिष्टोऽस्य जनको गुरुद्योतदडके किल वरुण पसस्तमरुणात् गुरु सकच सनिते स पुनरगुणन्दैतनानं भवद्भक्ते त्वं परममपि विज्ञानं च ससि तत् पिता श्रवन् प्रकरामखिलं दत्त्वस्तुतिपुरं रुसादाः प्रहिनादाहं कुलकथकस्ते बलमिति बलं मे वैकुण्ठस्तव च जगतं कपि स बलं सवेयव त्रेत्रैकौलम्य सकलमिति धीरो यमगतीत् अरेख्यवसु कवसु सकला जगत्मन्तहरिरिति प्रभिन्ते समस्ततभवं कलिटकरौ व्यालौ दिष्टुः अतः पश्चाद्विनस्नो न हि विद्युत्मोत्स्मितसहस कृप्तमन् विश्वात्मन् पवनपुरुष पुरवासन् मृदय माम्. Shri Krishnaya Parabrahmane Namaha. I apologize for my cold and cough in between. So sorry. No. नरसिंहावतारवर्णनम् स्तम्भे घट्टयतो हिरण्यकशिपोः कर्णौ समाचूर्णयन् आकूर्णज्जगदण्डकुण्डकुहरो घोरस्वपाभूत्रवः श्रुत्वायं किल दैत्यराजहृदये पूर्वं कदाप्यश्रुतम् कम्पश्कश्चन सम्पपात चलितोऽप्यम्भोजपूर्विष्टरात् दैत्ये दिक्षु विसृष्टचक्षुषी महासम्भ्रम्भिनि स्तम्भतस्सम्भूतं न मृगात्मकं न मनुजाकारं वपुस्ते विभो किं भीषणमेतदद्भुतमिति भ्रान्तचित्ते सुरे विस्फूर्जत्तधवलोग्ररोमविकसद्वश्मा समाजृम्भथाः तप्तस्वर्णसवर्णघूर्णदधिरुक्षाक्षं शटाकेसर प्रोत्कम्बप्रणिकुम्भिताम्बरमहो जीयातवेदं वपुः व्याप्त महादरी सखमुखं खट्कोग्रवल्कन्महा महाजिह्वा दृश्यमानसुमहा दंष्ट्रायुगोट्टामरम् उत्सर्पत्वलिभङ्गभीषणहनुं ह्रस्वस्तवीयस्तरग्रीवं पीवरतोषतोद्गतन नकक्रूरां शुद्धूरोल्पनम् व्योमोल्लङ्घिकनागनोपमगनप्रत्वाननिर्तावितः स्पर्धालुप्रकरं नमामि भवतस्तन्नारसिंहं वपुः
नूनं विष्णुरयं निहन्यमुमिति भ्राम्यत्कथाभीषणं दैत्येन्द्रं समुपात्रवन्तमधृता दोरभ्यां पृथुभ्याममुं वीरो निर्गलितोऽथ कटकफलगेहे गृह्णन् विचित्रश्रमान् व्यावृण्वन् पुनरापपात भुवनग्रासोद्यतं त्वामहो भ्राम्यन्तं दितिजातमं पुनरपि प्रोगृह्यतोर्भ्यां जवात् द्वारेथोरुयुगे निपात्य नखरा वृक्काय वक्षो भुवि निर्भिन्दन्नधिगर्भनिर्भरगलत्रक्ताम्बुभक्तोत्स्तवम् पायमुधैरयो बहुजगत् संहारि सिंहारवान् त्यक्त्वा तं हतमाशु रक्तलहरी सिक्तो नमत्वर्ष्मणि प्रत्युत्पत्य समस्तदैत्यपटलीं सागात्यमाने त्वयि भ्राम्यत् भूमिविकम्पिताम्बुधिकुलं व्यालोलशैलोत्करं प्रोत्सर्पत्खचरं चराचरमहोतुस्थामवस्थां तधौ तावन्मांसवपाकरालवपुषं घोरान्त्रमालाधरं त्वामध्ये सभमित्थकोपमुषितं दुर्वारकुर्वारवम् अभ्येतुं न शशाक कोऽपि भुवने दूरे स्थिता भीरवः सर्वविरिञ्च वासवमुखाः प्रत्येकमस्थोषत भूयोऽप्यक्षतरोक्षधाम्नि भवति ब्रह्माज्ञया बालके प्रह्लादे पदयोर्नमत्यपभये कारुण्यभाराकुलः शान्तस्त्वं करमस्य मूर्ध्नि समदाः स्तोत्रैरतोऽयतः तस्या कामधियोऽपि ते नितवरं लोकाय चानुग्रहम् एवं नाटितरौद्रचेष्टितविभो श्रीतापनीयापितः श्रुत्यन्तस्फुटगीत सर्वमहिमन्न अत्यन्तशुद्धा कृते तत्तादृन्निखिलोत्तरं पुनरहो कस्त्वां परोल्लङ्घयेत् प्रह्लादे प्रिय हे मरुत्पुरपदे सर्वामयात् पाहि माम् प्रह्लाद प्रिय हे मरुत्पुरपदे सर्वामयात् पाहि माम् प्रह्लाद प्रिय हे मरुत्पुरपदे सर्वामयात् पाहि माम् श्री कृष्णाय परब्रह्मणे नमः। Chapter 26 Gajendra Moksha Varnanam. Indradumnyah Pandya Khandadirajaha Tvatbhaktatma Chandanadrau Kadachit Tvatsevayam Magnadhiro Luloke Naiva Gastyam Praptamati Yakamam Kumbo Dhutis Sambrita Krodabaraha Staptatma Tvam Hasti Bhuyam Bhajeti Saptva Tainam Pratyagat Sopilebe Hasti Datram Tvatsmriti Vyakti Dhanyam Dugdha Bodher Matya Bhaji Trikute Krida Chaile Yutapoyam Vasabihi Sarvanja Jantu Natya Varstita Satya Tvadbhaktanam Putra Notkarshalabha
श्वेनस्तेना दिव्यदेशत्वसक्त्या सोऽयं खेदान प्रजानन् कदाचित् शैलप्रान्ते घर्मकान्तः ससर्यां यूतैः सार्धं त्वत्प्रणुन्नोभिरेमे हुहुस्तावत् देवलस्यापि शापत् ग्राहीभूतस्तज्जले वर्तमानः जाग्राहैनं हस्तिनं पाददेशे सन्त्यार्तं हि शान्तिदोषी श्वकानां त्वत्सेवाया वैभवादुर्निरोधं युत्यन्तं त्वं वत्सराणां सहस्रं प्राप्ते काले त्वत्पदैकगृह्यसिद्ध्यै नक्राक्रान्तं हस्तिवर्यं व्यदास्त्वम् अर्तिव्यक्ता प्राक्तनज्ञानभक्तिः सुन्दोक्षिप्तैः पुण्डरीकैः समर्चन् पूर्वाभ्यस्तं निर्विशेषात्मनिस्तं स्तोत्रं श्रेष्ठं सोन्वघाति परात्मन् श्रुत्वा स्तोत्रं निर्गुणस्तं समस्तं ब्रह्मे साधेर्नाहमित्यप्रयाते सर्वात्मा त्वं भूरि कारुण्यवेगात् तात्क्षर्यारूढः प्रेक्षितो भूः पुरस्तात् हस्तीन्द्रं तं हस्तपद्मेन धृत्वा चक्रेण त्वं नक्रवर्यं व्यदारीः गन्धेर्वेऽस्मिन् मुक्तक्षापे सहस्ति त्वत्सारूप्यं प्राप्य दीप्यते स्म एतावृत्तं त्वां च मां च प्रगेयो गायेत् सोऽयं भूयसे श्रेयसे स्यात् इत्युक्त्वैनं तेन सार्धं गतस्त्वं विष्णो पाहि वातालयेश इति श्रीकृष्णाय परब्रह्मणे नमः। श्रीकृष्णाय परब्रह्मणे नमः। दशकं 27 पालाळि मथनവും कूर्मावतारम्। दुर्वासासुरवनिताप्तदिव्यमाल्यं शक्राय स्वयमुपदाय तत्र भूयः नागेन्द्रप्रतिमृदिते शशापशक्रं काक्षान्दिस्त्वदितरदेवतांशजानां शापेन प्रतिदजरेथ निर्जरेन्द्रे देवेष्वप्यसुरजितेषु निष्प्रभेषु शर्वाद्याः कमलजमेत्य सर्वदेवा निर्वाणप्रभवसमं भवन्तमापुः ब्रह्माद्यैस्तुतमहिमा चिरं तदानीं प्रादुष्यन् वरदपुरः परेण धाम्ना हे देवादिदिजकुलैर्विधाय सन्धिं पीयूषं परिमथतेति पर्यशास्त्वं सन्धानं कृतवदिदा न वै सुरौखे मन्धानं नयति मदेन मन्दराद्रिं भ्रष्टेऽस्मिन् बदरमिमोद्वहन् खगेन्द्रे सद्यस्त्वं विनिहितवान् पयः पयोधौ आधाय द्रुतमथवा सुखिं वरत्रां पादोधौ विनिहित सर्वबीजजाले प्रारब्धे मदनविदौ सुरासुरैस्तैः व्याजात्वं भुजगमुखे करो सुरारीन् क्षुब्दाब्द्रौ क्षुभितजलोदरे तदानीं दुग्धाब्धौ गुरुतरभारदो निमग्ने देवेषु व्यथिततमेषु तत्प्रियैषी प्राणैषिः कमटतनुं कठोरपृष्ठां वज्रादिस्थिरतरकर्परेण विष्णो विस्तारात् परिगतलक्षयोजनेन अम्बोदेः कुहरगदेन वश्मणा त्वं निर्मग्नं क्षितितरनाथमुन्निनेथ उन्मग्ने झटिति तदा धराधरेन्द्रे निर्मेधुर्दृढमिह सम्मदेन सर्वे आविश्य द्विदयगणे विसर्पराजे वैवश्यं परिशमयन्न विवृधस्तान् उत्थाम भ्रमणजवोन्नमद्गिरीन्द्रन्यस्तैगस्थिरतरहस्तपङ्कजं त्वाम् अभ्रान्ते विधिगिरिशादयः प्रमोदात्
उद्भ्रान्तानुनूरुपात पुष्पवर्षाः दैत्यौखे भुजगमुखा निलेन तप्ते तेनैव त्रिदशकुलेऽपि किञ्चिदार्ते कारुण्यात् तव किल देववारिवाहाः प्रावर्षन्नमरगणान् दैत्यसङ्घान् उद्भ्राम्यद्बहुतिमिनक्रचक्रवाले तत्राब्धौ चिरमधिदेवि निर्विकारे एकस्त्वं करयुगकृष्टसर्पराजः सम्राजन् पवनपुरेश पाहि रोगात्. श्रीकृष्णाय परब्रह्मणे नमः. श्रीकृष्णाय परब्रह्मणे नमः. दशकं 28 लक्ष्मी स्वयंवर वर्णनम्. गरलं तरलानलं पुरस्तात् जलधेरुद्विजगालकालकूटम् अमरस्तुतिवादमोदनिघ्नो गिरिशस्तन्निपपौ भवत्प्रियार्थम् विमतत्सु सुरासुरेषु जातासुरभिस्तां ऋषिशून्यदास्त्रिधामन् हयरत्नम् अभूतबे तेबरत्नम् द्युतरुश्चाप्सरसुरेषु तानि जगदीश भवत्परा तदानीं कमनीया कमला बभूव देवी अमलामवलोक्य यां विलोलः सकलोऽपि स्पृहयां बभूव लोकः त्वयि दत्तहृदे तदैव देव्यै त्रिदशेन्द्रो मणिपीठिकां व्यतारीत् सकलोपहृताभिषेचनीयैः ऋषयस्तां श्रुतिगिर्भिरभ्यषिञ्चन् अभिषेकजलानुपदिमुग्ध त्वदपाङ्गैरवभूषिताङ्गवल्लीं मणिकुण्डलपीतचेलहारप्रमुखैस्ताम् अमरादयोन्भूषन् भरणश्रजमातभृङ्गनादां ददती सा कुचकुम्भमन्दयाना पदशिञ्चितमञ्जुनूपुरा त्वां कलितव्रीलविलासमाससाद गिरिशद्रुहिणादि सर्वदेवान् गुणभाजोऽप्यविमुक्तदोषलेशान् अवमृश्य सदैव सर्वरम्ये निहिता त्वय्यनयापि दिव्यमाला उरसा तरसा ममानितैनां भुवनानां जननीमनन्यभावां त्वदुरो विलसद्दीक्षणश्रीपरिवृष्ट्या परिपुष्टमास विश्वम् अतिमोहनविभ्रमा तदानीं मदयन्ती खलु वारुणी निरागात् तमसः पदवीं अदास्त्वमेनं अतिसम्माननया महासुरेभ्यः तरुणाम्बुदसुन्दरस्तदा त्वं ननु धन्वन्तरिरुत्थितोऽम्बुराशेः अमृतं कलशे वहन् कराभ्याम् अखिलार्तिं हर मारुतालयेश. श्रीकृष्णाय परब्रह्मणे नमः. Since I'm traveling, I might have a bad connection. So, Devanam Amrutopalabdhi Prakara Varnanam Utgachastava Karadmridam Haratsu Daityeshu Tana Sharananuniya Devan Sadhyastiro Dadita Deva Bhavat Prabhavat Udyastava Sthuya Kalahaditida Babhuvuhu Shyama. Am I on the right tune, Rajesh ji? I'll just correct you. It goes Shyamam Ruchapi Vayasapi Tanum Tadanim. Okay. Shyamam Ruchapi Vayasapi Tanum Tadanim Praptosi Tunga Kuchamandala Bhanguram Tvam Piyusha Kumbha Kalaham Parimuchya Sarve Trishna Kulaha Pratiyayustava
दुरोजकुम्भे का त्वं मृगाक्षि विभजस्व सुधामिमामिति आरूढरागविवशान् अभियाचतो मून् विश्वस्य ते मयि कथं कुलटास्मि दैत्याः सुविश्रवसितानतानीः मोदात् सुधा कलशमेषु ददत्सु सा त्वं दुष्टेष्टितं मम सह त्वमिति ब्रुवाणा पङ्क्तिप्रबोधविनिवेशितदेवदैत्या लीलाविलास गतिभिः समताः सुधां ताम् अस्मास्वियं प्रणयिनीत्यसुरेषु तेषु जोषं स्थितेष्वत समाप्य सुधां सुरेषु त्वं भक्तलोकवशगो निजरूपमेत्य स्वर्भानुमर्दपरिपीतसुधं व्यलावीः त्वत्तः सुधाहरणयोग्यफलं परेषु दत्त्वा गते त्वयि सुरैः खलु ते व्यगृह्णन् घोरे मूर्च्छतिरणे बलिदैत्यमाया व्यामोहिते सुरगणे त्वमिहा विरासीः त्वं कालनेमिमथ मालिमुखाञ्जगन्ध शक्रो जगान् बलिजम्भवलान् सपाकान् शुष्कार्द्र दुष्करवधे नमुचौ च लूने फेनेन नारदगिरान्यरुणोरणं त्वं योषावपुर्दनुजमोहनमाहितं ते श्रुत्वा विलोकन कुतूहलवान् महेशः भूतैः समं गिरिजया जगतः पदं ते स्तुत्वा ब्रवीदभिमितं त्वमतोतिरोधाः आरामसीमनि च कुन्दगदा तलीलालोलायमाननयनां कमनीं मनोज्ञां त्वामेष वीक्ष्य विगलद्वसनां मनोभू वेगादनङ्ग भूयोऽपि विद्रुतवतीमुपधाव्य देवो वीर्यप्रमोक्ष विकसत्परमार्थबो तन्मानि तस्तव महत्वमुवाच देव्यै तद्दादृशस्त्वमववातनिकेतनाथ श्रीकृष्णाय परब्रह्मणे नमः। श्रीकृष्णाय परब्रह्मणे नमः। दशकं 30 वामनावतार। शक्रेण संयति हतोऽपि बलिर्महात्मा शुक्रेण जीविततनुकृदिवर्थितोष्मा विक्रान्तिमान् भयनिलीनसुरां त्रिलोकीं चक्रे वशे सतव चक्रमुखादभीदः पुत्रार्थिदर्शनवशादतिथिर्विषण्णा तं काश्यपं निजपदिं शरणं प्रपन्ना त्वत्पूजनं तदुदितं हि प्रयोव्रताख्यं सा द्वादशाहमचरत् त्वयि भक्तिपूर्णा तस्यावधौ त्वयि निलीनमदेरमुष्याः श्यामश्चतुर्भुजवपुः स्वयमाविरासीः नम्रां च मिह भवत्तनयो भवेयं गोप्यं मदीक्षणमिति प्रलपन्नयासीः त्वं काश्यपे तपसि सन्निदधत्तदानीं प्राप्तोऽसि गर्भमदिदोः प्रणुतो विधात्रा प्रासूत च प्रकटवैष्णवदिव्यरूपं सा द्वादशी श्रवणपुण्यदिने भवन्तम् पुण्याश्रमं तमभिवर्षदि पुष्पवर्षैः हर्षाकुले सुरगणे
कृततूर्यघोषे बद्ध्वाञ्जलिं जय जयेदि नुतः पितृभ्यां त्वं तत्क्षणे पटुतमं वडुरूपमाधाः तावत् प्रजापतिमुखैरुपनीयमौञ्ची दण्डाजिनाक्षवलयादिभिरर्च्यमानः देदीप्यमानवपुरीश कृताग्निकार्यः त्वं प्रास्थिता बलिगृहं प्रकृताश्वमेधम् गात्रेण भावि महिमोजितगौरवं प्राग् व्यावृण्वतेव धरणिं चलयन्नयासीः छत्रं परोष्मतिरणार्थमिवादधानो दण्डं च दानवजनेषु वसन्निधातुम् तां नर्मदोत्तरतटे हयमेधशालाम् आसेदुषित्वैरुचा तव रुद्धनेत्रैः भास्वान् किमेष दहनोऽनु सनल्कुमारो योगीनुकोऽयमिति शुक्रमुखै शशङ्के आनीतमाशु भृगुभिर्महसाभिभूतैः त्वां रम्यरूपमसुरः पुलकावृताङ्गः भक्त्या समेत्य सुकृती परिणिज्य पादौ तत्तोऽयमन्यधृतमूर्धनितीर्थतीर्थम् प्रह्लादवंशजतया क्रतुभिर्द्विजेषु विश्वासतोऽनुतदिदं दिदिजोऽपि लेभे यत्ते पदाम्बुगिरिशस्य शिरोभिलाल्यं सत्त्वं विभो गुरुपुरालय पालयेताः। परब्रह्मणे नमः. Thank you everyone. We'll wrap it up here. आन्ध्रानन्दावबोधात्मकमनुपमितं कालदेशावधिभ्यां निर्मुक्तं नित्यमुक्तं निगमशतसहस्रेण निर्भास्यमानम् अस्पष्टं दृष्टमात्रे पुनरुरुपुरुषार्थात्मकं ब्रह्मतत्त्वं तत्तावद्भाति साक्षात् गुरुपवनपुरे हन्त भाग्यं जनानां कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यत् सकलं परस्मै नारायणायेति समर्पयामि. Thank you. You all did a wonderful job. You just took an hour and 15 minutes, right, for 20 dashakams. So it doesn't take much time. So you can also practice amongst yourselves when you get chance. Okay. Thank you. Thank you, Rajesh. Thank you, Rajesh. Thank you. Thank you. Thank you. Thank you, everyone. Bye.